हरिः ओम्। ओम श्री गुरुभ्यो नमः। नमः सर्वेभ्यः। सर्वेषां हार्दं स्वागतम्। आदौ प्रार्थनं कुर्मः। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ज्ञानं देहि स्मृतिं देहि, विद्यां देहि सरस्वती, प्रतिष्ठां कवितां देहि, शक्तिं शिष्य प्रबोधिकाम्। वसुदेवसुतं देवं कंसचाणूरमर्दनं, देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे, नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। धन्यवादः सर्वेभ्यः। इदानीं किञ्चित् वयं पूर्वतनश्लोके किञ्चित् द्रष्टुमासीत्, तद् दृष्ट्वा प्राक्टीस् कुर्मः अद्य। अस्तु, अत्र अस्तु। त्रैगुण्यविषया वेदाः, निस्त्रैगुण्यो भवार्जुन, निर्द्वन्द्वो नित्यसत्त्वस्थः, निर्योगक्षेम आत्मवान् इति। अहं पदच्छेदं सर्वम् अहम् उक्तवती, किञ्चित् विवरणम् अहम् अद्य पश्यामः। अस्तु, अत्र त्रैगुण्यः इत्युक्ते अत्र त्रयः गुणः अत्र वयं जानीमः। अत्र त्रयः गुणः इत्युक्ते सत्त्व रजतमः इति। अत्र त्रयाणां गुणानां भावः वा कर्मः वा इति, अत्र तद् फलं वा इति त्रयः गुणाः सन्ति इति। अत्र सत्वं रजः तमः इत्येवं तेषां भावः अथवा तेषां कर्म एतदेव त्रैगुण्यम् इति उच्यते। अत्र भावार्थे अत्र तत्र विद्यते एतद् तदेव एव विषयः येषां ते इति त्रैगुण्यविषयाः इति। तत्र विग्रहः अस्ति अत्र भवति। अत्र द्वितीयम् अस्ति अत्र वेदाः इति। वेदः अत्र पूर्वभागस्य ग्रहणं भवति, वेदान्त ग्रहणम् एव इति। अत्र कर्मकाण्डस्य ग्रहणम् अपि भवति इति अत्र ज्ञातव्यम्। अनन्तरं निस्त्रैगुण्यः इति अपि अस्ति। अत्र त्रयाणां गुणानां भावः यस्मात् अत्र निर्गतः इति, अत्र सः निस्त्रैगुण्यः इति भवति। अनन्तरं अत्र निर्द्वन्द्वः इति अस्ति। अत्र निर्गतं द्वन्द्वं यस्य सः इति, द्वन्द्व इति भावेन अत्र द्वैतभावेन, यस्मात् द्वैतः अत्र सुखः दुःखः वा इति, अत्र लाभः अलाभः वा, जयः अजयः वा इति अत्र वयं दृष्टवन्तः खलु। अत्र यतः अत्र द्वित्वम् अत्र दृश्यते, तादृशः भावः इति अत्र। अनन्तरं नित्यसत्त्वस्थः, अत्र सत्त्वे तिष्ठति इति सत्त्वस्थः इति। अनन्तरं सत्त्वगुणाश्रितः भवति इति सत्त्वस्थः। सत्त्वप्रधानः इति अत्र नित्यसत्त्वस्थः इत्युक्ते अत्र तद् नाम सर्वदा कदापि सत्त्वगुणे एव सः भवति, सत्त्वगुणप्रधानः भवति इति। पुनः अत्र निर्योगक्षेमः इति अस्ति। अत्र तद् निर्गतं योगक्षेमं यस्मात् सः इति भवति। अत्र योगः अत्र इत्युक्ते अप्राप्तस्य प्राप्तिः योगः, प्राप्तस्य रक्षणं क्षेमः इति उच्यते। तद् द्वयमपि यस्य न भवति अथवा यः तद् द्वयमपि न करोति सः निर्योगक्षेमः इति उच्यते। पुनः अत्र आत्मवान् इति अस्ति। अत्र आत्मवान् इत्युक्ते अत्र आत्मनिष्ठः इति। आत्मनि निष्ठता येन प्राप्तः सः आत्मवान्, आत्मज्ञानद्वारा सः निष्ठा प्राप्ता इति। अत्र ब्रह्मणि एव तिष्ठति इति अत्र अर्थं भवति अत्र। अनन्तरम् अत्र हे अर्जुन, वेदाः
त्रैगुण्यविषयाः त्वं भव इति। अनन्तरं त्वं कीदृशः भव इत्युक्ते अत्र निस्त्रैगुण्यः त्वं भव। अनन्तरं त्वं निर्द्वन्द्वः भव, त्वं नित्यसत्त्वस्थः भव, त्वं निर्योगक्षेमः भव, अनन्तरं त्वम् आत्मवान् भव इति अत्र अर्थं भवति। अनन्तरं अत्र वेदाः इत्युक्ते अत्र कर्मकाण्डभागाः इति सः भागाः त्रिगुणप्रधानः वर्तते इति अत्र उच्यते। अत्र सत्त्व रजः रजतमः च इति अत्र त्रैगुण्य इति शब्देन किं ज्ञायते इत्युक्ते अत्र यदा गुणप्रधानेन संसारः जायते इति, अत्र कर्मबन्धः भवति इति तद् वयम् अग्रे पश्यामः। अत्र त्रिभिः गुणैः वयं कर्मनिबद्धाः भवामः इति, तेन संसारः अपि जायते। अतः अत्र साक्षात् वेदाः इत्युक्ते त्रैगुण्यविषयाः सन्ति, फलं दृष्ट्वा तत्र सर्वम् उक्तमस्ति एव इति। अत्र संसारविषयाः वेदाः इति, अतः तस्मात् त्वं बहिरागच्छतु इति अर्थः भवति। अतः भवान् निस्त्रैगुण्यः भव इति अर्थः भवति। इत्युक्ते अत्र गुणातीतः भवान् इति अत्र अर्जुन प्रति इति तद् कथनं साध्यते इत्युक्ते निर्द्वन्द्वः भव, सर्वत्र समः भवितव्यः इति, सुखे दुःखे अपि समः भव इति वयं दृष्टवन्तः किल पूर्वे, तदेव अत्र प्रथम बुद्धिः स्थिरः भवेत्। यदा अत्र सत्त्वस्थः भवति चेत् एषः बुद्धिः भवति नित्यसत्त्वस्थः एव इति। सर्वदा सत्त्वप्रधानः भव इत्यत्र निर्योगः क्षेमः भव इति। निर्योगक्षेमः अत्र ईश्वरस्य कार्यं तव कार्यं नास्ति, अतः एतद् ईश्वरस्य कार्यम् अस्ति, अतः भवान् योगः वा क्षेमः वा भवता न करणीयः। तथा अत्र भूत्वा क्षेमः भव इत्यत्र। एतद् कथं कर्तुं शक्यते, पुनः अत्र बुद्धिविपरिणामं तत्र करणीयः, अतः तत्र निर्योगक्षेमं कर्तुं शक्यते आत्मज्ञानद्वारा अथवा आत्मनिष्ठत्वेन तद् साधनीयः। अतः आत्मवान् भव इति। अनन्तरं प्रथमम् आत्मज्ञानवान् भव, आत्मज्ञानेन आत्मज्ञानतत्त्वेन तत्र आत्मनिष्ठता भवतु। तद् अनन्तरं तथा निर्योगक्षेमः भव, तथा नित्यसत्त्वस्थः भव, तथा निर्द्वन्द्वः भव, तथा निस्त्रैगुण्यः भव इत्येतत् तत्र उच्यते। अत्र विपरीतेन अत्र एतद्रीत्या वक्तुं शक्यते इति अर्थः भवति। अस्तु, इदानीं त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन, निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान्। राम राम भगिनी। अस्तु, त्रैगुण्यविषयाः वेदाः निस्त्रैगुण्यः भव अर्जुन निर्द्वन्द्वः नित्यसत्त्वस्थः निर्योगक्षेमः आत्मवान्। त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन। निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान्। अत्र निर्योगक्षेम किञ्चित् द्वित्वं श्रूयते।
सारी त्रैगुण्यविषया वेदाः त्रैगुण्यविषया वेदाः त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निस्त्रैगुण्यो भवार्जुन निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्द्वन्द्वो नित्यसत्त्वस्थः निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् निर्योगक्षेम आत्मवान् निर्योगक्षेम आत्मवान् त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् सम्यक् विश्य वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगेक्ष्म आत्मवान् क्षेम निर्योगक्षेम निर्योगक्षेम आत्मवान् त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगेक्षम आत्मवान् निर्योगक्षेम निर्योगक्षेम आत्मवान् सम्यक् त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् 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 अग्रिमश्लोकं पश्यामः यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः अत्र पदपरिचयः एवमस्ति यावान् अर्थः उदपाने सर्वतः
संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः इति पदच्छेदः अस्ति। अनन्तरम् अन्वयः एवम् अस्ति अत्र यथा यावान् अर्थः उदपाने तावान् सर्वतः संप्लुतोदके तथा तावान् विजानतः ब्राह्मणस्य सर्वेषु वेदेषु तावान् ब्रह्मणि इति अत्र भवति अथवा अस्ति इति अत्र भवति। किञ्चित् भिन्नम् अस्ति अत्र। अस्तु पश्यामः। अत्र यावान् अत्र यत् परिणामान् इति वक्तुं शक्यते। अर्थः अत्र प्रयोजनम् इति। उदपाने अत्र जलाशये इति भवति अत्र। अनन्तरं सर्वतः अत्र सर्वत्र इति भवति। संप्लुतोदके अत्र जलापूर्णे सरसि इति अधिकजलम् अस्ति तद् इति वक्तुं शक्यते। अत्र संप्लुतोदके इति अर्थः। यावान् अत्र यत् परिणामान् परिमाणान् इति भवति अत्र। अनन्तरं विजानतः अत्र ज्ञानिनः इति भवति। यद् जानाति यः जानाति यः सम्यक् जानाति इति वास्तविकविषयं यः सम्यक् जानाति इति अर्थः अत्र। ब्राह्मणस्य इति पण्डितस्य अत्र ब्राह्मणस्य इत्युक्ते बहवः अर्थः अत्र भवति। ब्राह्मणकुले जातः इति भवति, अन्यत् अपि भवति। पश्यामः। सर्वेषु अत्र सकलेषु वेदेषु इति अत्र वेदेषु एव तावान् अत्र तत्परिमाणम् इति माणम् इति भवति अत्र। अनन्तरं अस्ति अत्र यः वास्तविकविषयं सम्यक् जानाति तादृशं गुण ब्राह्मणः इति अत्र कर्मकाण्डे यद् प्रयोजनं लभ्यते तदेव प्रयोजनम् अथवा तस्मात् अधिकप्रयोजनं ज्ञानयोगे लभ्यते इति तात्पर्यं भवति अत्र। अत्र उदाहरणत्वेन उपमानत्वं दर्श्यते। यदा कस्मिंश्चित् जलाशये यद् प्रयोजनं भवति तद् प्रयोजनं संप्लुतोदके समुद्रे अथवा नद्यामपि तद् प्रयोजनं विद्यते एव इति। अत्र कूपे लघुजलम् अस्ति। तद् कूपे लघुजलेन यद् प्रयोजनं भवति तद् प्रयोजनं नद्यां यद् जलम् अस्ति तेन जलेन अवश्यं तद् प्रयोजनं भवति एव इति। तथैव अत्र कर्मकाण्डे यद् प्रयोजनम् अस्माभिः दृश्यते तद् प्रयोजनं ज्ञानकाण्डे अपि अथवा ज्ञानयोगे अपि द्रष्टुं शक्यते अस्ति इति अर्थः। किमर्थम् इत्युक्ते अत्र एतादृश उच्यते इत्युक्ते अत्र ज्ञानयोगस्य अथवा कर्मयोगस्य महिमा बोधयितुम् एतद् उच्यते। महिमाविचारे एतद् अन्तिमश्लोकः भवति एतद् श्लोकः। अतः यथा यावान् अर्थः उदपाने दृष्टः तावान् अर्थः सर्वतः इति संप्लुतोदके अपि दृश्यते इति अपि च अत्र यावत् प्रयोजनम् अल्पजलाशये दृष्टं तावत् प्रयोजनं नद्यामपि दृश्यते इति। कूप्याम् अपि विजानतः ब्राह्मणस्य यावत् प्रयोजनं सर्वेषु वेदेषु दृष्टं तावत् विजानतः ब्राह्मणस्य तावत् प्रयोजनं ब्रह्मणि अपि दृश्यते। अत्र केन दृश्यते इति अत्र विजानता ब्राह्मणेन तद् दृश्यते इति भावः। अनन्तरम् अत्र अल्पे जलाशये स्नानपानादिकं प्रयोजनं यत् भवति तत्सर्वं सर्वत्र जलेन परिपूर्णे सरोवरे अवश्यं भवति इति। तथा वेदेषु प्रतिपादितानां कर्मणाम् आचरणेन यावान् आनन्दः तावान् पण्डितस्य ब्रह्मज्ञानात् अवश्यं भवति। अल्पे यत् सिद्ध्यन्ति तद् अवश्यं महति सिद्ध्यत्वेन इति भावः भवति इति अत्र अर्थं भवति। अस्तु, इदानीं यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। अत्र सर्वतः इति भवति, विसर्गस्य सकारः भवति। नमस्ते भगिनी। यावान् अर्थः उदपाने
उदपाने सर्वतः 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 संप्लुतोदके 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 तावान् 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 सर्वेषु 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 वेदेषु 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 ब्राह्मणस्य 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 विजानतः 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 यावानर्थ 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 उदपाने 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 सर्वतः संप्लुतोदके सर्वतः संप्लुतोदके सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु तावान् सर्वेषु वेदेषु तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः यावानर्थ उदपाने यावानर्थ उदपाने यावानर्थ उदपाने सर्वतः संप्लुतोदके सर्वतः संप्लुतोदके सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु तावान् सर्वेषु वेदेषु तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः यावानर्थ उदपाने यावानर्थ उदपाने यावानर्थ नर्थ उदपाने सर्वतः संप्लुतोदके सर्वतः संप्लुतोदके सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु तावान् सर्वेषु वेदेषु तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः संप्लुतोदके यावानर्थ उदपाने सर्वतः संप्लुतोदके यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः सम्यक् यावानर्थ उदपाने सर्वतः संप्लुतोदके सर्वता आं भगिनि यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः अल्पप्राण एव ब्राह्मण आं भगिनि ब्राह्मणस्य विजानतः यावानर्थ उदपाने
सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः अग्रिमश्लोकं पश्यामः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि अत्र पदच्छेदः कर्मणि एव अधिकारः ते मा फलेषु कदाचन मा कर्मफलहेतुः भूः मा ते सङ्गः अस्तु अकर्मणि इति अनन्तरम् अन्वयम् एवम् अस्ति अत्र कर्मणि एव ते अधिकारः फलेषु कदाचन मा भूत् कर्मफलहेतुः मा भूः अकर्मणि ते सङ्गः मा अस्तु इति भवति अनन्तरं पदार्थः एवम् अस्ति अत्र ते इत्युक्ते अत्र तव इति कर्मणि एव क्रियायाम् एव अधिकारः इति अर्हता इति भवति अत्र फलेषु प्रयोजनेषु कदाचन कदापि मास्तु कर्मफलहेतुः कर्म प्रयोजनस्य कारणम् इति मा भूः मा भव ते तव अकर्मणि कर्मनाचरणे इति भवति अत्र कर्मनाचरणे सङ्गः अभिलाषः मा अस्तु मा भवतु इति पदार्थः अत्र अनन्तरं तात्पर्यम् अस्ति अत्र वयं दृष्टवन्तः सर्वदा एतद् श्लोकः प्रचलितम् अस्ति अत्र कर्मणि एव अधिकारः फलेषु कदाचन मा भूत् अधिकारः इति अत्र मा भूत् इति त्वं कर्मफलहेतुः मा भूः इति पुनः अकर्मणि ते सङ्गः अथवा अस्तु इति अत्र भवति अनन्तरम् अस्मिन् श्लोके अपि अग्रिमश्लोकः भवति तदपि अर्थः क्वचित् भिन्नः भवति अनन्तरम् अधिकारः इत्युक्ते अत्र सर्वत्र शास्त्र अपि च भाषायां च अधिकारः शब्दस्य अर्थः भवति अत्र अर्हता इति अपि अर्थः अस्ति अनन्तरं कथं ज्ञायते अधिकारः अत्र अधिकारी तस्य अधिकारः अत्र तस्मिन् शास्त्रे अधिकारः तस्य अधिकारः तस्मिन् शास्त्रे विद्यते इति अधिकारः इति अधिकारी इति भवति अत्र अनन्तरं पूर्वतनश्लोके पश्यामः चेत् अत्र ज्ञानानिष्ठा या प्राप्त्यर्थं यः अधिकारः या अर्हता अस्ति तस्याः अधिकारयाः प्राप्तेः पूर्वम् इति अर्थः सर्वत्र अपि तदेव अर्थः दृश्यते अनन्तरम् इदानीम् अस्य श्लोकस्य अर्थद्वयम् अस्ति अत्र एकः अर्थः भवति अत्र साक्षात् अर्जुनस्य कृते अर्जुनेन किं करणीयम् इति अत्र उच्यते अनन्तरं द्वितीयं तु अत्र सर्वेषां कृते अस्माकं कृते एव कर्मयोगस्य स्वरूपम् अत्र उच्यते अर्जुनाय किम् उच्यते इति पश्यामः चेत् अत्र कर्मणि एव ते अधिकारः अत्र प्रश्नः कः
अर्जुनस्य स्थितिः का इति पश्यामः चेत् अत्र अस्ति अत्र अर्जुनः सर्वं त्यक्त्वा सन्न्यासाश्रमम् अनुसरितुं सः सिद्धः अस्ति वस्तुतः कर्मणि एव तव अधिकारः इति अत्र अनन्तरं द्वितीयं तु अत्र फलेषु अधिकारः मा भूत् इति अत्र पूर्वतनश्लोके वयं अस्माभिः दृष्टवन्तम् अत्र लाभालाभौ जयाजयौ च समीकृत्वा कर्मं कुरु इति उक्तवन्तः किल अत्र अतः फलविषये चिन्ता मास्तु केवल कर्मं कुरु इति अनन्तरं कर्म मा त्यजतु इति अपि अत्र अत्र अस्ति अत्र अनन्तरं कर्मयोगस्य स्वरूपं कथम् उच्यते इति अत्र पश्यामः चेत् अत्र यद् किमपि वयं कर्मं कुर्मः तत्र भागद्वयं भवति एकं तु कर्मकरणम् अत्र अनन्तरं द्वितीयं तु तस्य कर्मणः फलं प्राप्तिः इति अत्र प्रथमम् अस्ति कर्मणि एव अधिकारः इति वर्तते अत्र इति उच्यते अत्र अस्माकम् अधिकारः कर्मणि एव भवति कर्मकरणे एव भवति इति अत्र द्वितीयम् अत्र पश्यामः चेत् अत्र फलेषु कदाचन अधिकारः मास्तु इति उक्तम् अत्र कदापि मा भूत् कर्मफलातृष्णा मा भूत् इति अत्र अर्थः भवति क्षम्यताम् अनन्तरं यदि कर्मफलतृष्णा न भवति तर्हि कर्मफलहेतुः अपि न भवति इति नाम जन्मप्राप्तिः यदा अत्र कर्मफलम् इच्छा भवामः तदा कर्मफलहेतुः भवामः इति अत्र वस्तुतः अत्र अदृष्टफलस्य बोधः जायते कर्मफल इत्यनेन तद् पुण्यं वा पापं वा अत्र उभयस्य अपि निरसनम् इति अवगन्तव्यम् अत्र अनन्तरं चित्तशुद्धिः भवति पुण्यपापविवेचनेन चित्तशुद्धिः अपि भवति इति अनन्तरं पुनः अधिकारः इति शब्देन किं पृच्छ्यते अत्र अर्हता इति उच्यते परन्तु अत्र कर्मकरणीयम् एव इति न उच्यते अत्र कर्मकरणे अधिकारः अस्ति इत्युक्ते सः कर्म कुर्यात् न कुर्यात् फलतृष्णा मा भूत् अतः कर्मफलहेतुः अपि न भवति इति अनन्तरम् अधिकारः तेन कर्मः न करोमि कर्म त्यजामि इति चेत् अत्र तदपि मास्तु इति उच्यते अत्र अकर्मणि ते सङ्गः मास्तु अत्र कर्म इत्यनेन विहितं कर्म अपि च गृहीतव्यं कर्म इति अत्र विहितः कर्मम् इति अत्र वयं ग्रहणीयम् अत्र कर्मणि अत्र विधद्वयम् अस्ति प्रथमम् अस्ति अत्र कर्तव्यकर्म अनन्तरं काम्यकर्म इति अनन्तरम् अत्र फलतृष्णा न भवेत् कदापि इति कर्तव्यकर्म वदति अनन्तरं विहितकर्म नित्यकर्म नैमित्तिककर्म इति अपि वक्तुं शक्यते अत्र अनन्तरं द्वितीयमस्ति उदरपूर्णेन अस्माकं शरीररक्षणार्थं यद् भोजनं क्रियते तद् कर्तव्यकर्म इति अत्र परन्तु तत्र रुचिकरभोजनं पुनः अत्यधिकभोजनं खादनं तादृशं सर्वमपि काम्यकर्म इति वक्तुं शक्यते अत्र उदाहरणरूपेण वयं पश्यामः चेत् अत्र किमपि कार्यं करोमि चेत् प्रतिफलं न अपेक्षणीयम् इति अतः कर्तव्यकर्मणि एतादृशं भवति यदि अस्माभिः इष्टतमं फलं प्राप्यते तदानीं तत्र तृष्णा भवति यदि अनिष्टतमं भवति तदानीम् तदानीं त्यजामः तादृशभावना मास्तु सर्वदा कर्मफलतृष्णा मा भवेत् मा भूत् इति अत्र आशयः कस्यचित् अवस्थायाम् अपि कर्मफलतृष्णा मा भूत् इति यदि कर्मफलतृष्णा फल स्यात् तद् कर्मफल प्राप्तेः हेतुः स्याः तद् मा भूत् इति अर्थः भवति अनन्तरं तव कर्माचरणे एव अधिकारः फलविषये तव अधिकारः नास्ति त्वं कर्मणः फलस्य अपेक्षां मा कुरु फलापेक्षया कर्म कुर्वन् तत्काले तत्फले आत्मानं हेतुमपि मा कुरु कर्मणः अनाचरणे अपि तव अभिलाषः मा भवतु इति कृष्णस्य बोधः अस्ति अत्र इदानीं कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि कर्मणि
कर्मणि एव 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 अधिकारः अधिकारः ते मा ते मा फलेषु फलेषु कदाचन कदाचन मा कर्मफलहेतुः मा कर्मफलहेतुः भूः भूः मा ते माते सङ्गः सङ्गः अस्तु अस्तु अकर्मणि अकर्मणि कर्मणि एव अधिकारः कर्मणि एव अधिकारः ते मा फलेषु कदाचन ते मा फलेषु कदाचन मा कर्मफलहेतुः हेतुर्भूः मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि मा ते सङ्गोऽस्त्व कर्मणि कर्मण्येवाधिकारस्ते कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि मा ते सङ्गोऽस्त्व कर्मणि कर्मण्येवाधिकारस्ते कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि मा ते सङ्गोऽस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि कर्मणेवाधिकारस्ते मा फलेषु कदाचन फा नास्ति महोदय फा एव
कर्मणेवाधिकारस्ते कर्मण्ये नकार यकार कर्मण्ये कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः फल मा कर्म फल मा कर्मफल फा नास्ति फा इत्युक्ते हिन्दी मध्ये फा इति वदति फा एतद् महाप्राण फा मा कर्मफलेतुर्भूः फलहेतुर्भूः मा कर्मणफलहेतुर्भूः मा ते संज्ञोस्त्व कर्मणि संगोस्त्व संगोस्त्व कर्मणि कर्मणेवाधिकारस्ते मा फलेषु कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलेतुर्भूः मा ते संज्ञोस्त्व कर्मणि प्राक्टिस् करोतु कर्मण्येवाधिकारस्ते कर्मण्येवाधि एकं वदतु प्लीस् महोदय वदतु कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोऽस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोऽस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोऽस्तव कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोऽस्त भगिनि भूहुः नास्ति हेतुर्भूः ओके मा कर्मफलहेतुर्भूः मा ते संगोस्तव कर्मणि संगोस्त्व मा ते संगोस्तव कर्मणि स्तव नास्ति मा ते संगोस्त्व मा ते संगोस्त्व कर्मणि एवम् एकवारं कर्मण्येव अधिकारस्ते एवं न स्प्लिट् मा करोतु कर्मण्येवाधिकारस्ते कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोस्तव कर्मणि संगोस्तव अस्ति वा इदानीं संगोस्त्व कर्मणि एवं मा ते संगोस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः हेतु नास्ति हेतुर्भूः मा ते भूः इति अस्ति अत्र हेतुर्भूः मा ते संगोस्तव कर्मणि संगोस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोस्तव कर्मणि संगोस्तव न संगोस्त्व ओके मा ते संगोस्त्व कर्मणि आगच्छति ओके अग्रिमश्लोकं पश्यामः योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वयोग उच्यते योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वयोग उच्यते अत्र पदच्छेदः एवम् अस्ति योगस्थः कुरु
कर्माणि संगम त्यक्त्वा धनञ्जय सिद्ध्योः समः भूत्वा समत्वं योगः उच्यते इति अत्र। अनन्तरम् अन्वयम् एवमस्ति धनञ्जय इति अत्र सम्बोधनम् अस्ति। संगम त्यक्त्वा सिद्ध्योः समः भूत्वा योगस्थः कर्मणि कुरु समत्वं योगः इति उच्यते। योगः इति किम् उच्यते इत्युक्ते समत्वम् इति योगः इति उच्यते इति अत्र अस्ति। अनन्तरं हे अर्जुन अत्यासक्तिं परित्यज्य अत्र लाभालाभयोः विषये समाभावनया चिन्तयन् एकाग्रमनस्कः भूत्वा अनन्तरं कर्मणि आचर लाभालाभयोः विषये समानतया व्यवहारः योगः इति उच्यते इति अत्र अस्ति। अत्र किञ्चित् वयम् अत्र भवतः आसक्तिं त्यक्त्वा अत्र सिद्धि असिद्धि अत्र समबुद्धियुक्त्वा योगे स्थितः भूत्वा कर्तव्यकर्मां कुरु एतद् समत्वम् एव योगः इति उच्यते इति अत्र उक्तम् अस्ति। किञ्चित् एव अस्ति, किमपि नास्ति अत्र। अस्तु, एवमेव अत्र क्षम्यतां मैम, वेरेदो कामिकरदे कर्मजं, सारी। योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्योः समो भूत्वा समत्वयोग उच्यते। अत्र संगं त्यक्त्वा, संगम् अत्र अनुस्वारः अस्ति, संगं त्यक्त्वा इति भवति। अनन्तरं समत्वै अनुस्वारानन्तरं यकार अस्ति, यकार भवति। अत्र योस् विसर्गस्य सकार भवति। अस्तु, हरि ओम्। योगस्थः कुरु कर्माणि संगम एकवारं त्यक्त्वा धनञ्जय सिद्ध्योः समः भूत्वा समत्वं योगः उच्यते। योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्योः समः भूत्वा समत्वं योगः उच्यते। योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्योः समो भूत्वा समत्वयोग उच्यते। योगस्थः कुरु कर्माणि
सङ्गं त्यक्त्वा धनञ्जय सङ्गं त्यक्त्वा धनञ्जय सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा सिद्ध्यसिद्ध्यो समो भूत्वा सिद्ध्यसिद्ध्यो समो भूत्वा समत्वयोग उच्यते समत्वयोग उच्यते समत्वयोग उच्यते योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वयोग उच्यते सिद्ध्यसिद्ध्यो समो भूत्वा समत्वयोग उच्यते सिद्ध्यसिद्ध्यो समो भूत्वा समत्वयोग उच्यते योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वयोग उच्यते योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वयोग उच्यते योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धसिद्ध्योः समो भूत्वा समत्वयोग उच्यते योगस्थ कुरु कर्माणि अत्र महोदय जिह्वामूल्य अस्ति योगस्थः ओके योगस्थ कुरु कर्माणि हा उच्यते अत्र स्तः योगस्थः कुरु कर्माणि एवं न योगस्थः कुरु कर्माणि अर्ध हकार योगस्थ कुरु प्राक्टिस् करोतु आगच्छति सङ्गं त्यक्त्वा धनञ्जय त्वा नास्ति त्यक्त्वा त्यक्त्वा धनञ्जय सङ्गं त्यक्त्वा धनञ्जय सिद्ध्योः समो भूत्वा सिद्ध्योस् अत्र विसर्गस्य सकार भवति उपरि सिद्ध्योः समो भूत्वा इति भवति सिद्ध्योः समो भूत्वा समत्वयोग उच्यते सम्यक् किञ्चित् पश्यतु प्राक्टिस् करोतु आगच्छति महाप्राण किमपि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यस्यो समो भूत्वा सिद्ध्यसिद्ध्यो समो भूत्वा समत्वयोग उच्यते योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय अस्ति किल त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वयोग उच्यते योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वयोग उच्यते योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वयोग उच्यते वृंदा भगिनी
योगस्थः कुरु कर्माणि सङ्घं त्यक्त्वा धनञ्जय सिद्धयो समो भूत्वा सिद्ध्या ओके सिद्धयो समो सिद्ध्या सिद्ध्योस् सिद्ध्यो समो भूत्वा समत्वयोग उच्यते योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यो समो भूत्वा समत्वयोग उच्यते योगस्तः कुरु कर्माणि सङ्गं त्यक्त्वा योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वयोग उच्यते योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा सिद्ध नास्ति सिद्ध्यसिद्ध्योः समो भूत्वा समत्वै योग उच्यते पुनरेकवारं पठतु पठतु योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वै योग उच्यते पठति वा भगिनी अभवत् भगिनी पञ्चजनान् अस्तु त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वयोग उच्यते यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतेर्मम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु।